अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञ विदो यज्ञ क्षपित कर्मसाः अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञ विदो यज्ञ क्षपित कर्मसाः अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञ विदो यज्ञ क्षपित कर्मसाः अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञ विदो यज्ञ क्षपित कर्मसाः अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञ विदो यज्ञ क्षपित कर्मसाः अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञ विदो यज्ञ क्षपित कर्मसाः अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञ विदो यज्ञ क्षपित कर्मसाः अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञ विदो यज्ञ क्षपित कर्मसाः अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञ विदो यज्ञ क्षपित कर्मसाः अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञ विदो यज्ञ क्षपित कर्मसाः अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञ विदो यज्ञ क्षपित कर्मसाः अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञ विदो यज्ञ क्षपित कर्मसाः